केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। स्रष्टुनाद्या वहति विधिहुतं याह वीर्या च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं यामाहुः सर्वबीजप्रकृतिरित्यया प्राणिनः प्राणवन्तः प्रत्यक्षा विप्रपन्नस्तनुभिर्वतु वस्ताभिरष्टाभिरीशः स्निग्धजनसंविभक्तं हि दुःखं सह्यवेदनं भवति इति प्रसिद्धमेकं वाक्यम् अत्र शाकुन्तले लभ्यते। तस्य अर्थोऽपि उपपादितः। स्निग्धजने संविभक्तं उक्तं प्रतिपादितं निवेदितं दुःखं सह्यवेदनं भवति, सोढुं शक्यं भवति। सह्या वेदना यस्य तत् सह्यवेदनं दुःखं। दुःखं कथमपि दुःखं निवारणीयम्, अपनोदनीयं, मार्जनीयम्। उद्धरेद् आत्मनात्मानम्। आत्मनः दुःखं स्वयमेव सः आत्मा एव निवारयेत्। उपायः कः इति चेत् सुहृत्सु तद्दुःखं निवेदनीयम्। महान् क्लेशो जातः किं करवाणि इति न ज्ञायते इति एवं निवेदनेन स्वदुःखभारः न्यूनः भवति। सः अर्थः वाक्यस्य अस्य। प्रकृते शकुन्तलायाः दुःखं किम् इति स्पष्टतया ते सख्यौ न जानीतः, ज्ञातुमिच्छतः। तदर्थम् उभेपि कथयतः स्निग्धजनसंविभक्तं मे दुःखं सह्यवेदनं भवति। हे प्रिये शकुन्तले, अत एव अयं निर्बन्धः तव किं जातम् उच्यताम् इति। एतत् उभयोः सख्योः अनसूया प्रियंवदयोः वचनं श्रुत्वा राजा ब्रवीति, पृष्टा जनेन समदुःखसुखेन बाला नेयं न वक्ष्यति मनोगतमाधिहेतुम् दृष्टो निवृत्य बहुशोऽप्यनया सतृष्णम् अत्रान्तरे श्रवणकातरताङ्गतोऽस्मि। पृष्टा जनेन समदुःखसुखेन बाला ने न इयं न वक्ष्यति मनोगतम् आधिहेतुम् दृष्टः निवृत्य बहुशः अपि अनया सतृष्णम् अत्रान्तरे श्रवणकातरतां गतः अस्मि। कथमन्वयः? समदुःखसुखेन जनेन पृष्टा बाला इयं मनोगतम् आधिहेतुं न वक्ष्यति इति न। दृष्टः ही अनया तरलायतलोचनया अस्ति वा? अनया सतृष्णं निवृत्य बहुशः दृष्टः अपि अहम् अत्रान्तरे श्रवणकातरतां गतोऽस्मि। पुनः अन्वयः उच्यते। समदुःखसुखेन जनेन पृष्टा बाला इयं
मनोगतम् आधिहेतुं न वक्ष्यति इति न हि सतृष्णं निवृत्य बहुशः दृष्टोपि अहम् अत्रान्तरे श्रवण तद्वचः इति अस्ति वा नास्ति अत्रान्तरे श्रवणकातरतां गतोऽस्मि। इदानीम् अन्वयार्थः अवलोकनीयः। समदुःखसुखेन जनेन समं दुःखं सुखं च यस्य सः समदुःखसुखः जनः। सुखदुःखयोः समानतया समभावं समभागं सुखदुःखयोः समभागं यः गृह्णाति सः जनः सुखदुःखसमः समदुःखसुखः। समं दुःखं सुखं च यस्य सः समदुःखसुखः जनः। अरुन्धती प्रियंवदा इत्यर्थः। समदुःखसुखजनः शकुन्तलायाः सुखं च दुःखं च समानरूपेण आत्मनः एव सुखं दुःखमिति भावेन के गृह्णीतः? शकुन्तलायाः प्रियसख्यौ अनसूया प्रियंवदौ। अतः अनसूया प्रियंवदा चेति जनः समदुःखसुखः जनः। एवं समदुःखसुखेन जनेन समदुःखसुखः जनः इत्युक्ते आत्मीयमित्रमिति तात्पर्यम्। आत्मीयमित्रं मित्राणि बहूनि भवन्ति, बहुविधानि भवन्ति। तत्र कानिचन अथवा केचन सुहृदः भवन्ति तृतीयावरणे भवन्ति, केचन द्वितीयावरणे भवन्ति, अन्ये केचन एव प्रथमावरणे भवन्ति। प्रथमावरणसुहृदः एव आत्मीयसुहृदः इति कथ्यन्ते। ये सुहृदः पापान् निवारयति योजयते हिताय गुह्यं निगूहति गुणान् प्रकटीकरोति आपद्गतं च जहाति आपद्गतं न जहाति ददाति काले इति यत् सन्मित्रलक्षणमुक्तं तादृशलक्षणभाजः ये भवन्ति ते एव सुहृदः अत्र विवक्षिताः। तादृशसुहृत्वमस्ति, मैत्री अस्ति शकुन्तलायाः अनसूया प्रियंवदाभ्यां सह। तस्मात् अनसूया प्रियंवदा चेति जनः समदुःखसुखः इति तात्पर्यम् इदानीमेव मया उक्तं। समदुःखसुखेन जनेन अनसूया प्रियंवदाख्येन जनेन पृष्टा दुःखस्य कारणं किम् इति पृष्टा बाला इयं। बाला मुग्धा इत्यर्थः। बाला शब्देन मुग्धा इति स्वीकरणीयं। बाला इति लघ्वी UKG मध्ये पठति इति न चिन्तनीयं। बाला इति शब्दस्य मुग्धा इत्यर्थः। मुग्धा इत्युक्ते कोमलस्वभावा इत्यर्थः। धोका नहि जानाति इति। द्वन्द्वं न जानाति। प्रगल्भायाः प्रौढायाः नायिकायाः बुद्धिचातुर्यं भवति। तादृशचातुर्य अनभिज्ञा एव मुग्धा भवति। दुग्धमिति जलं ददाति चेदपि दुग्धभावेन जलं पिबति। दुग्धमिति चूर्णं मिश्रीकृत्य दीयते चेदपि दुग्धमिति भावेन पिबति। सुण्णकरडु कोट्रु हालु अंत तिळुकुळु। एतादृश मौढ्यं मुग्धा इयं शकुन्तला मनोगतम् आधिहेतुं न वक्ष्यति इति न। मनोगतं मनसि विद्यमानम् आधिहेतुम् आधेः कारणम्। आधिः इत्युक्ते मनोव्याकुलता। व्याधिः शरीरस्य खलु।
शरीरस्य शारीरिकक्लेशः व्याधिः, मानसिकक्लेशः आधिः इत्येव खलु। आधिव्याधिहरन्द्रोणां मृत्युदारिद्र्यनाशनम् इति उच्यते खलु निरञ्जनभट्टैः। एवं मनोगतम् आधिहेतुं मनोगतमेव भवति। संबद्ध क्लेशः एव आधिः इति उच्यते। तथापि मनोगतम् इति कथनेन तस्य दार्ढ्यसम्पादनमेव अवगन्तव्यं। ज्ञातं वा? आधिहेतुम् इति कथनेनैव मनोगतम् इति सिद्ध्यति। यतो आधिः मनस्सम्बद्धक्लेशः एव, मानसिकक्लेशः एव, किन्तु मनोगतमिति पुनः कथनस्य दार्ढ्यसम्पादनम् इति अवगन्तव्यं। नाम अत्यन्तक्लेशम् आपन्ना, जातस्य अत्यन्तक्लेशस्य हेतुं कारणं न वक्ष्यति इति न वदति इति न इत्युक्ते वदत्येव। द्वौ प्रकृतार्थं ब्रूतः इति नियमः। न वदति न वक्ष्यति इति न इत्युक्ते निश्चयेन वक्ष्यति, नूनं वक्ष्यति इति अर्थः। नूनं वक्ष्यति इत्युक्ते न उक्तवती, वक्ष्यति, एतावता नोक्तवती। यतो हि अनया नाम शकुन्तलया चञ्चलाक्ष्या, चञ्चलदृष्ट्या सा किं कृतवती? सतृष्णम् इत्युक्ते, तृष्णा इत्युक्ते अभिलाषा, सतृष्णम् इत्युक्ते अभिलाषसहितं साभिलाषं निवृत्य परावृत्य हिंतिरुगी परावृत्य बहुशः दृष्टः अपि अहं, बहुवारं दृष्टोऽपि शकुन्तलया परावृत्य बहुवारं दृष्टः अपि अहम्। अत्रान्तरे श्रवणकातरताङ्गतोऽस्मि, अत्रान्तरे एतस्मिन् समये एतन्मध्ये श्रवणकातरतां, तद्वचश्रवणकातरतां, तद्वचश्रवणकुतूहलतां गतः प्राप्तः अस्मि इति अन्वयार्थः। पुनरुच्यते, समदुःखसुखेन जनेन, आत्मीयसखीजनेन, अनुसूया प्रियं वदाख्येन पृष्टा बाला इयं, बहुवारं पृष्टा, इदानीमेव इतः पूर्वमेव व्याधेः मानसिकक्लेशस्य कारणं किम् इति बहुवारं पृष्टा। इयं मनोगतम् आधिहेतुं न वक्ष्यति इति न, मनसि विद्यमानम् आधेः कारणं न वक्ष्यति इति न वदिष्यति इति न, अवश्यं वदिष्यति एव। हि निश्चयेन अनया चञ्चलाक्ष्या शकुन्तलया सतृष्णं साभिलाषं निवृत्य परावृत्य दृष्टोऽपि अहम्, असकृत् बहुशः दृष्टोऽपि असकृत् दृष्टः अपि अहम्। अत्रान्तरे एतदभ्यन्तरे अस्मिन् अवसरे तद्वचश्रवणकातरतां गतोऽस्मि, प्राप्तोऽस्मि इति पद्यस्य अर्थः। अभिप्रायः कः? सा शकुन्तला अपि मां बहुवारं दृष्टवती, परावृत्य मां दृष्टवती। अवगतं? परावृत्य दर्शनं तु जातं तस्याः, तावता किं मम शकुन्तला माम् अवश्यं
अङ्गीकरिष्यति इति निश्चयो वा न वक्तुं न शक्यते। मम तथा श्रवणकुतूहलबुद्धिः अस्ति, सः किं वक्ष्यति इति अङ्गीकरिष्यति इत्येव मम न निश्चयः। एतावता वचसा किमपि नोक्तं खलु, दर्शनमेव, केवलदर्शनेन निर्णेतुं शक्यते वा? बहुवारं दृष्टवती अतः अहं सा माम् इच्छति, अहमपि ताम् इच्छामि इति कोऽपि पुरुषः विचिन्त्य अग्रे पदक्षेपं करोति चेत् तत्र 50-50 न निश्चयः भो। अयं पाठः ज्ञातव्यः। न निश्चयः अतः सः इतोपि कथं सन्देहं प्रकाशयति राजा इत्युक्ते सखीजनः अनसूया प्रियंवदा च तां पृष्टवत्यौ। एवं बहुवारं प्रश्नः कृतः ताभ्याम् इति कारणेन सा अवश्यं कारणं तु वदिष्यति। किं कारणमिति वदिष्यति, किन्तु किं वदिष्यति इति मम कुतूहलता अस्ति, भयमस्ति अन्तरङ्गे। किं वदिष्यति? अहम् आश्रमपदे विद्यमाना, अहम् अत्र आश्रमधर्मं पालयन्ती अस्मि, मम पृष्ठतः एव अनुधावति एषः कोऽपि पुरुषः इति यदि वदेत्, अतः किं वक्ष्यति इति श्रवणकातरतां गतोऽस्मि इत्यस्य सः अभिप्रायः। श्रवणकातरतां गतोऽस्मि अहं, यद्यपि सा बहुवारं दृष्टा, मया दृष्टा इति न, अहं तया बहुवारं दृष्टः, परावृत्य अहं बहुवारं दृष्टः। इसलिए आपको ये समझना है, बार बार कोई लड़की अगर देख ली तो देखने से ही आप उसमें फिदा नहीं होना, उसमें हाँ मत फंसो। बात वाक प्रमाण होता है, वचन ले लो, वचन सुनो, सुन के ही बाद ही वो आजकल दी गई बात भी टूट जाती है। देखने से क्या मतलब है? देखना क्या प्रमाण है ना? इसी अतः एतद् अत्र दुष्यन्तेन उच्यते, यद्यपि असकृत् सा तया अहं दृष्टोऽस्मि, परावृत्य दृष्टोऽस्मि, अत्रान्तरे मम श्रवणकातरता अपि जागरिता अस्ति। दृष्टः अहं बहुवारं, परावृत्य दर्शनम् अपि अभिलाषं प्रकाशयति वस्तुतः, किन्तु प्रकाशितः अभिलाषः एव परमप्रामाणिकः इति मन्तव्यं। तेन इदं स्वयं स्पष्टतया उक्तं, सा किं वक्ष्यति इति मम श्रवणकुतूहलबुद्धिरस्ति इत्यनेन तस्याः वचनमेव प्रमाणम् अनुरागविषये नायिकायाः नायकस्य वा वचनमेव प्रमाणम् इति निश्चयः। अत एव अस्माकं परम्परायां विवाहसंस्कारे वाग्दानविधिः इति कश्चन विधिरस्ति। विधिः सः, विधिः नाम स्मृतिविहितः धर्मः इत्यर्थः। वाग्दानविधिः, वाग्दानं परस्परं पुरुषः स्त्रीबन्धोः, स्त्री पुरुषस्य बन्धोः परस्परवचनविनिमयपूर्वकं निर्णयतः अस्य पुरुषस्य इयं स्त्री
अस्याः स्त्रियः अयं पुरुषः इति निश्चयः सुनिश्चिता भवन्तु इति उच्यते तत्र खलु वाग्दानविधौ सुनिश्चिताः भवन्तु भवन्तः इति अग्रीमेण्ट् तत् अग्रीमेण्ट् एव एङ्गेज्मेण्ट् इत्युच्यते। अतः यङ्ग् एज् मध्ये अन्यथा न भवेत्, अवश्यं एङ्गेज्मेण्ट् भवेत् इति सूचना अस्ति तत्र। अतः ज्येष्ठानाम् अयं कश्चन क्रमः, ज्येष्ठैः अवलम्बितः अयं क्रमः परमकारुणिकैः लोककल्याणकर्तृभिः महर्षिभिरुपदिष्टः विधिः, वाग्दानविधिः सर्वत्र वर्तते। भिन्नक्रमः भिन्नः स्यात्, विधिस्तु स एव वाग्दानविधिः। ततः परमेव वैवाहिकविधिः विवाहसम्बद्धः कार्यक्रमः आरभ्यते। पूर्वं निश्चयः अमुकस्य अमुकनाम्नीं कन्याम् अमुकनाम्ने पुरुषाय मम अमुकनाम्नीं कन्याम् अमुकस्य पुत्राय दास्यामि अहम् इति कन्यापिता वदति, वचनं ददाति इत्यर्थः। वचनमेव प्रमाणम् इति अत्र अस्माभिः ज्ञातव्यः। दृष्टो निवृत्य बहुशोऽप्यनया सतृष्णम् अत्रान्तरे श्रवणकातरतां गतोऽस्मि इत्यनेन ज्ञातव्यमस्ति। पृष्टा पृष्टा इत्युक्ते पृच्छज्ञीप्सायाम् इति धातुः, पृच्छति इति भवति खलु, तप् प्रत्ययः स्त्रियां पृष्टा इति। जनेन विशेष्यं भवति, समदुःखसुखेन इति विशेषणं भवति। समदुःखसुखेन जनेन, समदुःखसुखेन इत्यत्र समासः कथं? समं दुःखं सुखं यस्य सः समदुःखसुखः, तेन समदुःखसुखेन। बाला न इयं न वक्ष्यति, वक्ष्यति इत्यत्र वच परिभाषणे इति धातुः, लृट् लकारः। मनोगतं मनोगतं मनसि, मनोगतम् इत्यत्र समासः कथं? मनोगतं मनसि गतम् इति वा? मनसः गतं मनोगतं, गतं मनसः गतं मनोगतं न भवति तत्। मनसः गतं मनोगतं, गतं नाम प्राप्तं स्थितं, मनसा गतं वा मनसः गतं मनसः गतं। पश्यन्तु, आधिहेतुम् आधेः हेतुः तम् आधिहेतुं, हेतुः इत्युक्ते हेतुर्ना कारणं बीजं निदानं त्वादिकारणम् इति कोशः। कारणं बीजं। दृष्टः निवृत्त्य, निवृत्त्य इत्युक्ते वृत्तवर्तने इति धातुः, नि उपसर्गपूर्वक। ल्यप् प्रत्ययः परावर्त्य इत्यर्थः, परावृत्य तिरुगि, तिरुतिरुगि, तिरुतिरुगि इत्युक्ते पुनः पुनः दृष्ट्वा। बहुशः अपि अनया सतृष्णं, सतृष्णं तृष्णया सहितं सतृष्णं। तृष्णा इत्युक्ते इच्छा अभिलाषः। अत्रान्तरे, अत्रान्तरे इति सम्यक् समीचीनः शब्दः। एतन्मध्ये यदा अहं गतवान् तदा इत्यादि दीर्घवाक्यस्य प्रयोगः न कर्तुं नापेक्षते। यदा अहं गतवान् तदा सोऽपि आगतवान् इति वक्तव्यमस्ति इति चिन्त्यताम्। अत्रान्तरे सः आगतवान्, अलम्, अहं तस्य गृहम् आगतवान्, अहं तस्य गृहं गतवान्, मित्रस्य गृहं गतवान्, अत्रान्तरे बहिर्गतः सोऽपि समागतः इति वाक्यम्। अहं यदा तस्य गृहं गतवान् तदा तत्र नासीत्, यदा गतवान् तदा सोऽपि आगतवान्
इति दीर्घवाक्यस्य प्रयोगः नापेक्षितः। संस्कृतस्य शैली भवति। व्यासादयः महर्षयः अपि महाभारतादिषु ग्रन्थेषु एतादृशपदानि एव प्रयुज्य वाक्यानि व्यरीरचन्। अतः तत्र सुलभं भवति। वाक्यस्य नाम संस्कृतस्य शैली अपि तेन गृहीता भवति, आत्मसात् कृता। अत्रान्तरे इति पदं सम्यगस्ति वा? अत्रान्तरे मीन् वैल् इति उच्यते खलु आङ्ग्लभाषायां। मीन् वैल् एट् दि सेम् टैम् इति। श्रवणकातरतां गतोऽस्मि। श्रवणकातरतां, श्रवणस्य कातरः, कातरता, श्रवणकातरता। कातरस्य भावः कातरता। कातरत्वं नाम किं? भीतिः, केवलं कुतूहलं। कातरः इत्युक्ते भयम् इत्यर्थः। भय कुतूहलमिश्रितभयं। कातरशब्दस्य भयमित्यर्थः। गतोऽस्मि, गतोऽस्मि इत्यत्र कः सन्धिः? पूर्वरूपसन्धिः, पूर्वरूपसन्धिः। गतः अस्मि, गतस् अस्मि, गतौ अस्मि, गतो अस्मि, गतोऽस्मि। अकारः लुप्यते, पूर्वरूपं प्राप्नोति अकारः, पूर्वरूपसन्धिः। शकुन्तला, सखी यतः प्रभृति मम दर्शनपथमागतः सः तपोवनरक्षिता राजर्षिः ततारभ्य तद्गतेन अभिलाषेण एतदवस्थास्मि संवृत्ता। शकुन्तला प्रथमवारं स्वीयदुःखसन्निवेशं निरूपयति। सापि वस्तुतः न जानाति, मुग्धा नायिका। दुष्यन्तमहमिच्छामि इति वक्तुं न जानाति भो, मुग्धा अस्ति। यदा यतः प्रभृति राजा दुष्यन्तः मया दृष्टः ततः प्रभृति अहम् एतादृशीं स्थितिम् आपन्ना अस्मि इति यद् अनुभवति तदुक्तवती। तेनापि मौग्ध्यं ज्ञायते, इयं मुग्धा नायिका इति ज्ञायते। चतुरा भवति चेत् नायिका किं वदति? तथा किमपि नास्ति भो, ग्रीष्मकालाधिक्यं खलु, उरिशीत आಗಿದೆ, किञ्चित् विषमशीतज्वरः औष्ण्यकारणेन ಸ್ವಲ್ಪ उरिशीत। चतुरा भवति चेत् पृष्टः खलु, सा पृच्छति ज्वरः किं न सखि स्मरः किं न सखि ज्वरः। न सखी पृच्छति नायिकां प्रति, विरहितां नायिकां प्रति पृच्छति, स्मरः किम् इति पृच्छति। तदा वदति न सखि ज्वरः। स्मरपीडा नास्ति, ज्वरपीडा इति कथ्यते। प्रगल्भा नायिका चेत् चातुर्यं प्रकटयति। मुग्धा नायिका किं कथयति? यतः प्रभृति मम दर्शनपथमागतः सः तपोवनरक्षिता राजर्षिः। यदा तपोवनरक्षिता राजर्षिः मम दृष्टिपथमागतः। तपोवनरक्षिता राजर्षिः इति कथं ज्ञातं? पूर्वं राजर्षिः इति ज्ञानं नासीत्। यदा तपोवनं रक्षितवान् ततः प्रवृत्ति एव सः राजर्षिः इति ज्ञातमस्ति। जातं वा? दर्शनं तु पूर्वमेव जातम्। अतः यतः प्रवृत्ति मम दृष्टिपथमागतः सः तपोवनरक्षिता राजर्षिः दुष्यन्तः ततः आरभ्य तद्गतेन अभिलाषेण, ततः प्रवृत्ति तद्गतेन अभिलाषेण, तत्सम्बन्धिना अभिलाषेण इच्छया तदवस्थास्मि संवृत्ता। तदवस्था अथवा एतदवस्था संवृत्ता अस्मि।
एतदवस्था इत्युक्ते एषा अवस्था यस्याः सा ಏತದವಸ್ಥಾ ಸಂವೃತ್ತ ಅಸ್ಮಿ. ಈ ಅವಸ್ಥೆಯನ್ನು ಹೊಂದಿದ್ದೇನೆ. ಏತಾದೃಶ ಪೀಡಾಂ ಅನುಭವಾಮಿ. ರಾಜ ಸಹರ್ಷಂ. ಶ್ರುತಂ ಶ್ರೋತವ್ಯಂ. ಕ್ಯಾ ಬಾತ್. ಶ್ರುತಂ ಶ್ರೋತವ್ಯಂ. ವಚನಂ ಪಶ್ಯತು, ಕಾಳಿದಾಸಸ್ಯ ಪ್ರಯೋಗಃ. ಶ್ರೋತವ್ಯಂ ಶ್ರುತಮಿತಿ ನ. ಶ್ರುತಮಿತಿ प्रथमं यत् झटिति क्रिया समाप्तिः. क्रिया प्रथमं श्रुतं श्रोतव्यं. श्रुतं श्रोतव्यं श्रुतम् इति चेत् श्रोतव्यं किम् इति आकाङ्क्षा तिष्ठति. श्रोतव्यं किं न श्रुतम् इत्यपि भवितुमर्हति खलु. श्रोतव्यं न श्रुतम् इत्यपि भवितुमर्हति. विलम्बः भवति. श्रुतं श्रोतव्यम् इति प्रयोगेण तर्हि श्रोतव्यस्य अविलम्बिततया श्रुतत्वं सूच्यते. श्रोतव्यस्य अभिप्रायस्य यत् श्रोतव्यमासीत् तस्य अविलम्बिततया श्रुतत्वं. श्रुतं श्रोतव्यम्. वाल्मीकिः किं कथयति? दृष्टासीतेति तत्त्वतः इति प्रयुङ्क्ते. हनुमान् सीतायाः दर्शनार्थं लङ्कां गत्वा पुनरागत्य रामं प्रति किमवदत्? दृष्टा सीता. सीता दृष्टा इति नोक्तवान्. सीता दृष्टा इति इति उच्यते. सीता इति कथनानन्तरं न दृष्टा इत्यपि भवितुमर्हति. रामः किं श्रोतुम् अभिलषितः अस्ति, तस्य कुतूहलभावः कुत्र अस्ति? दृष्टा क्रिया सा एव अपेक्षिता अस्ति. दृष्टा इति सीता दृष्टा इति प्रयोगे विलम्बः स्यात्. दृष्टा इति अतः तावन्तमपि विलम्बं रामः सोढुं न शक्नोति इति सूचनाय महर्षिः वाल्मीकिः दृष्टा सीतेति तत्त्वतः इति प्रयुङ्क्ते. तद्वदत्रापि श्रुतं श्रोतव्यम् इति. तत्र वेगस्य तात्पर्यं भवद्भिः ग्राह्यं. तदेव काव्यसौन्दर्यम् इत्युच्यते. श्रुतं श्रोतव्यं. स्मर एव तापहेतुर्निर्वापयिता स एव मे जातः. दिवसैवार्धश्यामस्तपो तपात्यये जीवलोकस्य. स्मरः एव तापहेतुः निर्वापयिता सः एव मे जातः. दिवसः इव अर्धश्यामः तपात्यये जीवलोकस्य. यः तापहेतुः तदेव खलु. यः तापहेतुः सः एव. कथम् अन्वयः? तो अन्वयं पठतु. निर्वापयिता जातः. एवं वा? तपात्यये जीवलोकस्य. अर्धश्यामः दिवसः इव. तदेव खलु. अर्धश्यामः दिवसः इव. अग्रे मे स्मरः एव तापहेतुः स एव निर्वापयिता च जातः इति अन्वयः. तपात्यये जीवलोकस्य अर्धश्यामः दिवसः इव मे स्मरः एव
तापहेतुः स एव निर्वापयिता च जातः। तपात्यये, तपात्यये इत्युक्ते ताप समाप्तिकाले, ग्रीष्म समाप्तिकाले जीवलोकस्य जीवराशेः, ग्रीष्मसमाप्तिकालः इत्युक्ते कः? वर्षारम्भकालः, वर्षारम्भकालः इति अर्थः स्वीकरणीयः। वर्षारम्भकाले जीवलोकस्य दिवस अर्धश्यामः खलु, अर्धश्यामः दिवसः इव। अर्धश्यामः इत्युक्ते अर्धं श्यामवर्णविशिष्टः दिवसः इत्युक्ते छायाविशिष्टः इति। मेघानां छाया भवति। ग्रीष्मकाले मेघाः न भवन्ति इति कृत्वा सूर्यस्य आतपः पूर्णतया भूमौ पतति, तदा श्यामः इत्युक्ते छाया न भवति। वर्षारम्भे तु नीलमेघाः गगने विलसन्ति इति कृत्वा सूर्यस्य आतपः पूर्णतया न पतति, सूर्यस्य आतपम् आच्छादयति नीलः मेघः। सः तेन आच्छादनेन किं भवति? दिवसः अर्धश्यामः भवति, अर्धच्छायायुक्तः भवति, अर्धच्छायः भवति। नीलमेघस्य आतपाच्छादनेन तदुच्यते अत्र अर्धश्यामः दिवसः इव, अर्धच्छायायुक्तः दिवसः इव। किं भवति? मे मम दुष्यन्तस्य स्मरः एव, स्मरः एव कामः मन्मथः एव तापहेतुः, तापजनकः, सन्तापजनकः, पीडाजनकः, विरहजनकः स एव मन्मथः निर्वापयिता च ताप दूरीकरणकर्ता च अभवत् इत्यवोचत्। अन्वयार्थः ज्ञातो वा? भावः उच्यते। अन्वयार्थः अभिप्रायः कः अस्य? इदानीं दुष्यन्तस्य निश्वसिता निर्णयः जातः। यतः प्रवृत्ति दुष्यन्तदर्शनात् प्रवृत्ति अहम् एवं विधा संवृत्ता अस्मि इति शकुन्तलायाः वचनं श्रुत्वा हर्षमनुभवति दुष्यन्तः। हर्षस्य कारणं किं? शकुन्तला मयि अनुरक्ता इति ज्ञानं। तज्ज्ञाने सति दुष्यन्तस्य किं जातं? यो यः सन्देहः आसीत्, इयं मां परिणेष्यति वा न वा इत्यादि सन्देहः, सः सन्देहः दूरं गतः। तर्हि इदानीं निश्चयात्मकं ज्ञानम्, उत्कटैककोटिकज्ञानम् आसीत् खलु, संशयः आसीत्, इदानीं सः निश्चयरूपेण परिणतः, निश्चयात्मकं ज्ञानं सम्पन्नं। तेन सः हृष्टः अभवत्, हर्षं प्राप्नोत्। तद्वदति सः, एतत् पूर्वं मम यः मानसिकः क्लेशः आसीत्, तापः आसीत्, विरहः आसीत्, तस्य कारणं मन्मथवशादेव खलु। कामः एव अभिलाषं जनयति। कामः यदि न भवति तर्हि स्त्री तस्याः दर्शनेनापि सा मया परिणेतव्या इति इच्छा न उदेति। अतः तद्वशादेव, कामवशादेव साभिलाषं मनः, शकुन्तलाविषयकं साभिलाषं मनः दुष्यन्तस्य, एवं तस्याः शकुन्तलायाः अपि। इदानीं सः दुष्यन्तः कथयति, सः
मम विरहजनकः आसीत्, मम तापजनकः आसीत्। स एव मन्मथः इदानीं तापस्य निवारकः अपि अभूत्। तापस्य निवारकः कथम् अभूत्? उच्यताम्। मम तापजनकः मन्मथः, मम यः तापजनकः मन्मथः, यः मन्मथः तापजनकः आसीत् स एव मन्मथः तापनिवारकोऽपि अभूत् इति कथयति। तापजनकः इति विषयस्तु ज्ञातः, तापनिवारकः कथम्? शकुन्तला कथमित्युक्ते शकुन्तलायामपि तापं जनितवान् खलु, अतः मम तापनिवारकः। ज्ञातं वा? मम तापवर्धकः यः मन्मथः मम तापवर्धकः स एव मन्मथः मम तापनिवारकः। मम तापनिवारणं कथं? शकुन्तलायां तापजननद्वारा। शकुन्तलायां यदि सः विरहजनकः न भविष्यत् तर्हि मम तापनिवारकः न भविष्यत्। शकुन्तला अपि मयि अनुरक्ता इति कारणादेव इति ज्ञानेन खलु इदानीं मम तापः निवारितः। तदेव वदति सः। अवगम्यते खलु काव्यार्थः? अवगतः? ಅವನು ತಾಪ ನಿವಾರಕನೂ ಆದ. ಯಾವ ಮನ್ಮಥ ತಾಪ ಜನಕನಾಗಿದ್ದನೋ ಅವನೇ ತಾಪ ನಿವಾರಕನೂ ಆದ. ಶಕುಂತಲೆಯಲ್ಲಿ ಅನುರಾಗ ಉಂಟಾಗುವುದರಿಂದಾಗಿ ದುಷ್ಯಂತನಿಗೆ ಮನ್ಮಥ ತಾಪ ಜನಕನಾಗಿದ್ದ. ಶಕುಂತಲೆಗೆ ದುಷ್ಯಂತನ ಮೇಲೆ ಅನುರಾಗ ಉಂಟಾಗಿದ್ದರಿಂದಾಗಿ ದುಷ್ಯಂತನ ತಾಪ ನಿವಾರಕನೂ ಆದ. ಅವಗತಂ? ಸಾಪಿ ಮಯಿ ಅನುರಕ್ತಾ ಇತಿ ಕಾರಣೇನ ಇದಾनीं ಮಮ ನಿರ್ಣಯः ನಿಶ್ಚಯः ಸಂತೋಷः. ಇಲ್ಲ ಒಂದು ಸೈಡ್ ಆಗಿಬಿಡ್ತಿತ್ತು. ಯಾಂ ಚಿಂತೆಯಾಮಿ ಸತತಂ ಮಯಿ ಸಾ ವಿರಕ್ತ ಸಾಪ್ಯನ್ಯಮಿಚ್ಛತಿ ಸಜನೋನ್ಯರಕ್ತಃ ಇತಿ ಸ್ಥಿತಿಃ ಅಭವಿಷ್ಯತ್. ತದಾ ಕಿಂ ತಾಪನಿವಾರಣम् इति तु न भविष्यति. अतः अयमपि विषयः. काव्यार्थः इति उच्यते खलु. अयं काव्यार्थः गृहीतव्यः. शब्दार्थः सामान्यः सर्वैः गृह्यते. अयं काव्यार्थः. तेन अयमेव विवक्षितः अर्थः, अयमेव अभिप्रेतः अर्थः. पुरुषः कन्यामिच्छेत्, कन्या च पुरुषम् इच्छेत्. एवं परस्परं मैत्री साप्तपदीनं सख्यम् इति उच्यते खलु. साप्तपदीनं सख्यं सप्तपदी इति उच्यते खलु. एकमिषे विष्णुस्त्वान्वेतु, द्वे ऊर्जे विष्णुस्त्वान्वेतु, त्रीणि पदाय विष्णुस्त्वान्वेतु, चत्वारिमायो भवाय विष्णुस्त्वान्वेतु, पञ्चवशुभ्यो विष्णुस्त्वान्वेतु, षड्ऋतुभ्यो विष्णुस्त्वान्वेतु इति एकैकस्यापि पदस्य पदनिक्षेपस्य एकैकः अर्थः विलसितः अस्ति. सांकेतिकः सः विधिः. सप्तपदी इति विधिः विवाहे यः उच्यते, सांकेतिकः सः विधिः. जीवनपर्यन्तमपि आवां मिलितावेव पदक्षेपं कुर्वः इति संकेतः सः. संकेतेन ज्ञातव्यमस्ति. विवाहसमये सप्त पदानि गत्वा अनन्तरं ಗಂಡು ಹೆಣ್ಣು ಕಾಣುತ್ತೆ, ಹೆಣ್ಣು ವಾಡಿ ಕಾಣುತ್ತೆ. ಪುರುಷಃ ಸ್ತ್ರೀಯಂ ಪಶ್ಯತಿ, ಸ್ತ್ರೀ ಭಿತ್ತಿಂ ಪಶ್ಯತಿ. इति न भवेत्. अतः वैवाहिकः विधिः
परस्परम् उभयोः आभिमुख्यं सम्पादयति। इदमस्ति वैवाहिकविधेः रहस्यं। भारतीयवैवाहिकविधेः रहस्यमत्र अस्ति। अग्नेः मन्त्रस्य विदुषाम् आशिषाः तत्र परस्परम् आभिमुख्यं सम्पाद्यते, पुरुषस्य स्त्रियः च। इदमेव आभिमुख्यं दाम्पत्यस्य रहस्यमस्ति। सुखे दुःखे च द्वयोः आभिमुख्यम् अनवरतम् आमरणं स्यात्, तदा एव दाम्पत्यं गृहस्थधर्मः परिपालितो भवति। सुखमिव दुःखमपि क्षणिकम् आयाति। एवं दुःखे वैरस्यम् आयाति चेत्, वैरस् आयाति चेत्, दुःखे जाते विरसता, वैरस्यं वैरस् आयाति चेत् किम् उचितं वा? न। अतः अस्माभिः किम् उच्यते? अस्माभिः एवं सर्वदा उच्यते, दाम्पत्यं नाम किमस्ति? 63 दाम्पत्यं स्यात् इत्युच्यते। 63 दाम्पत्यं। 63 इत्युक्ते 6 3 पश्यति, 3 6 पश्यति। 6 इति लिखतु, 3 इति लिखतु। 6 3 पश्यति, 3 6 पश्यति। दाम्पत्यं 63 दाम्पत्यं स्यात्। सिम्बालिक् तत्, न तु 36। 36 न भवेत् इत्युच्यते। वयसः अपि विनोदः अस्ति अत्र। 36 अल्पं ड्यूरेबिलिटि अल्पमस्ति। 63 इति किञ्चित् वयसः आधिक्यमपि सूचयति। ड्यूरेबिलिटि आधिक्यं तदपि सूचयति। वयसः, आयुषः, तदपि रहस्यमस्ति। अतः 63 दाम्पत्यं स्यात्, कदापि 36 दाम्पत्यं न स्यात् इति अस्माभिः उच्यते। इदमेव रहस्यम् अत्र अस्माकं वैवाहिकविधौ उक्तमस्ति भो। वैवाहिकविधिः गान्धर्वविधिर्वा भवतु, ब्राह्मविधिर्वा भवतु, बहु रहस्यमस्ति खलु। इदमेव सूत्रत्रयं दाम्पत्यस्य गृहस्थधर्मस्य आभिमुख्यं, पतिपत्न्योः आभिमुख्यसम्पादकं सूत्रत्रयमस्ति। अड्जस्ट्मेण्ट्, अटाच्मेण्ट्, अण्डर्स्टाण्डिङ्ग् इति सूत्रत्रयम्। अड्जस्ट्मेण्ट्, अटाच्मेण्ट्, अण्डर्स्टाण्डिङ्ग्, एतत्त्रयमस्ति चेत् दुनिया में कर लो, दुनिया मुट्ठी में। दाम्पत्यधर्मः जितः भवति। इदमेव पूर्वजैः उक्तं, धर्मे च अर्थे च कामे च नातिचरितव्या त्वयेयं नातिचरामि इति। धर्मे अनतिचारः, धर्मे अतिचारः न कर्तव्यः, धर्मे अतिचारः न कर्तव्यः खलु। अर्थे अतिचारः न कर्तव्यः, कामे अतिचारः न कर्तव्यः। धर्मे अतिचारः न कर्तव्यः इति विषयमेव सूचयति अण्डर्स्टाण्डिङ्ग् इति सूत्रम्। अण्डर्स्टाण्डिङ्ग् भवेत्, नाम धर्मरहस्यं विज्ञाय द्वयोः जीवनचर्या स्यात्। अण्डर्स्टाण्डिङ्ग्। धर्मे नातिचरितव्यम् इति सूचना पूर्वजैः उक्ता। पुनः अर्थे नातिचरितव्यम्, अड्जस्ट्मेण्ट् इति सूत्रं वदति। अर्थविषये अड्जस्ट्मेण्ट् अपेक्षते। व्ययः कियान् कर्तव्यः, कथं कर्तव्यः, मम अपेक्षते एव इति सा कोलाहलं करोति चेत् न, अड्जस्ट्मेण्ट् अपेक्षते। अड्जस्ट्मेण्ट् अर्थविषयक अतिचारः न कर्तव्यः इत्यस्य सूत्रं तत् आधुनिकैः उक्तं। कामे च नातिचरितव्यम् इति प्राचीनैः ऋषिभिः उक्तं सूत्रम् अटाच्मेण्ट् इत्यनेन उक्तमस्ति। अटाच्मेण्ट् इति सूत्रम्। अतः एतत् सूत्रत्रयं दाम्पत्यस्य रहस्यं, गृहस्थधर्मस्य परिपालने सर्वैः पालनीयं सूत्रमस्ति इति अद्य एतावदुक्त्वा विरमामि।
विपरिलसित काव्य मनोज्ञ भाषा